ॐ भैरवाय नमः। ॐ नमः शिवाय। नमामि भैरवं देवं काशिकापुरपालकम्। कालकालं महाकालं भक्तानामभयप्रदम्। करालवदनं शान्तं त्रिनेत्रं नीलकन्धरम्। शूलखड्गधरं देवं वन्दे भैरवमव्ययम्। जटाजूटधरं देवं चन्द्ररेखाविभूषितम्। भस्माङ्गरागसंयुक्तं प्रणमामि कपर्दिनम्। डमरुध्वनिनिर्घोषै कम्पिताखिलभूतलम्। घोररूपधरं देवं स्मरामि भैरवेश्वरम्। श्वानवाहनमारूढं भक्तरक्षाव्रतस्थितम्। दीननाथं कृपानाथं भजे काशीविभूषणम्। कालपाशविनिर्मोक्त्रं कर्मबन्धविमोचनम्। मोहान्धकारनाशाय भजे कालान्तकप्रभुम्। भीतानां भयभङ्गाय शरणागतपालकम्। अनाथानां गतिन्नाथं नमामि भैरवं प्रभुम्। दुष्टदर्पविनाशाय धर्मसंस्थापनाय च साधूनां हितकर्तारं वन्दे रुद्रांशसम्भवम्। श्मशानभूमिसंवासं वैराग्यपरमाश्रयम्। जीवनस्य क्षणत्वं यः बोधयत्यन्तरात्मने। अविद्यागहनध्वान्तभास्करं ज्ञानरूपिणम्। हृदयस्थं महादीप्तं ध्यायामि भैरवं सदा। लोभमोहभयक्रोध शोकदुःखविनाशकम्। शरणं सर्वभूतानां भैरवं तं नमाम्यहम्। रिक्तहस्तोऽपि यो भक्त्या समुपेत्य नमेद्विभुम्। तस्य भक्तिं समालम्ब्य कृपां कुर्यात् कृपानिधिः। प्रभाते यः पठेन्नित्यं भक्त्या भैरवसंस्तवम्। मनसः शुद्धिमाप्नोति धैर्यं च लभते नरः। सायं यः कीर्तयेत् भक्त्या भैरवं परमेश्वरम्। तस्य चित्ते स्थिरा शान्तिः तस्य मार्गे शुभं भवेत्। आपद्भिः पीडितो भक्तः स्मृत्वा भैरवमीश्वरम्। धैर्यमाप्नोति शीघ्रं सः कृपां लभति शङ्करात्। न राज्यं न धनं याचे न याचे स्वर्गसम्पदम्। भवभक्तिं त्वयि स्थिरां मे देहि नाथ महाभैरव। अन्तकालेऽपि नेनाथ त्वन्नामैव मुखे भवेत्। त्वत्पादाम्बुजयोर्भक्तिः जन्म जन्मनि मेस्तु च। त्वमेव माता मे नाथ त्वमेव परमं धनं। त्वमेव बन्धुश्च सुहृत् त्वमेव शरणं मम। काशावाय दिवादेशे यत्र कुत्रापि मानवः भक्त्या स्मरति यो भैरवं तत्रैव काशिका शुभा। रुद्रस्य हृदयं ज्ञात्वा भैरवस्य स्वरूपतम्। यः पठेत् श्रद्धया नित्यं शिवभक्तिं स विन्दति। नमस्ते भैरवेशाय नमस्ते कालरूपिणे। नमस्ते रुद्ररूपाय नमस्ते भक्तवत्सल। नमस्ते दीननाथाय नमस्ते करुणाकर। नमस्ते विश्वनाथाय नमस्ते कालभैरव। भक्तिं मे देहि नाथ त्वं शुद्धिं देहि मनस्थितो। ज्ञान
जयतु भैरवो देवः जयतु भक्तवत्सलः जयतु काशिकानाथ जयतु त्रिपुरान्तकः कालभैरवमाश्रित्य निर्भयो भव मानव शिवना वसुधों पीत्वा शिवमन्ते वगच्छति ॐ भैरवाय नमः ॐ महाभैरवाय नमः दिगम्बरं महाघोरं दयापूर्णं कृपानिधिं दुर्गेयं देवदेवेशं ध्यायामि भैरवं प्रभुम् नमामि भैरवं देवं काशिकापुरपालकं कालकालं महाकालं भक्तानां भयप्रदम् करालवदनं शान्तं त्रिनेत्रं नीलकन्धरं शूलखड्गधरं देवं वन्दे भैरवमव्ययम् जटाजूटधरं देवं चन्द्ररेखाविभूषितं भस्माङ्गरागसंयुक्तं प्रणमामि कपर्दिनम् डमरुध्वनिनिर्घोषै कम्पिताखिलभूतलम् घोररूपधरं देवं स्मरामि भैरवेश्वरम् श्वानवाहनमारूढं भक्तरक्षाव्रतस्थितं दीननाथं कृपानाथं भजे काशीविभूषणम् कालपाशविनिर्मोक्त्रं कर्मबन्धविमोचनम् मोहान्धकारनाशाय भजे कालान्तकप्रभुम् भीतानां भयभङ्गाय शरणागतपालकम् अनाथानां गतिन्नाथं नमामि भैरवं प्रभुम् दुष्टदर्पविनाशाय धर्मसंस्थापनाय च साधूनां हितकर्तारं वन्दे रुद्रांशसम्भवम् श्मशानभूमिसंवासं वैराग्यपरमाश्रयम् जीवनस्य क्षणत्वं यः बोधयत्यन्तरात्मनि अविद्यागहनध्वान्तभास्करं ज्ञानरूपिणम् हृदयस्थं महादीप्तं ध्यायामि भैरवं सदा लोभमोहभयक्रोध शोकदुःखविनाशकम् शरणं सर्वभूतानां भैरवं तं नमाम्यहम् रिक्तहस्तोऽपि यो भक्त्या समुपेत्य नमेद्विभुम् तस्य भक्तिं समालम्ब्य कृपां कुर्यात् कृपानिधिः प्रभाते यः पठेन्नित्यं भक्त्या भैरवसंस्तवम् मनसः शुद्धिमाप्नोति धैर्यं च लभते नरः सायं यः कीर्तयेत् भक्त्या भैरवं परमेश्वरम् तस्य चित्ते स्थिरा शान्तिः तस्य मार्गे शुभं भवेत् आपद्भिः पीडितो भक्तः स्मृत्वा भैरवमीश्वरम् धैर्यमाप्नोति शीघ्रं सः कृपां लभति शङ्करात् न राज्यं न धनं याचे न याचे स्वर्गसम्पदम् भवभक्तिं त्वयि स्थिरां मे देहि नाथ महाभैरव अन्तकालेऽपि नेनाथ त्वन्नामैव मुखे भवेत् त्वत्पादाम्बुजयोर्भक्तिः जन्म जन्मनि मेस्तु च त्वमेव माता मे नाथ त्वमेव परमं धनं त्वमेव बन्धुश्च सुहृत् त्वमेव शरणं मम काशावाय दिवादेशे यत्र कुत्रापि मानवः भक्त्या स्मरति यो भैरवं तत्रैव काशिका शुभा रुद्रस्य हृदयं ज्ञात्वा भैरवस्य स्वरूपतम् यः पठेत् श्रद्धया नित्यं शिवभक्तिं स विन्दति नमस्ते भैरवेशाय नमस्ते कालरूपिणे नमस्ते रुद्ररूपाय नमस्ते भक्तवत्सल नमस्ते
नमस्ते दीननाथाय नमस्ते करुणाकर नमस्ते विश्वनाथाय नमस्ते कालभैरव भक्तिं मे देहि नाथ त्वं शुद्धिं देहि मनस्थितो ज्ञानं देहि दयां देहि मोक्षमार्गं प्रदर्शय जयतु भैरवो देवः जयतु भक्तवत्सलः जयतु काशिकानाथ जयतु त्रिपुरान्तकः कालभैरवमाश्रित्य निर्भयो भव मानव शिवनावसुधों पीत्वा शिवमन्ते वगच्छति ॐ भैरवाय नमः ॐ महाभैरवाय नमः दिगम्बरं महाघोरं दयापूर्णं कृपानिधिं दुर्गेयं देवदेवेशं ध्यायामि भैरवं प्रभुम् नमामि भैरवं देवं काशिकापुरपालकं कालकालं महाकालं भक्तानामभयप्रदम् करालवदनं शान्तं त्रिनेत्रं नीलकन्धरं शूलखड्गधरं देवं वन्दे भैरवमव्ययम् जटाजूटधरं देवं चन्द्ररेखाविभूषितं भस्माङ्गरागसंयुक्तं प्रणमामि कपर्दिनम् डमरुध्वनिनिर्घोषैकम्पिताखिलभूतलम् घोररूपधरं देवं स्मरामि भैरवेश्वरम् श्वानवाहनमारूढं भक्तरक्षाव्रतस्थितं दीननाथं कृपानाथं भजे काशीविभूषणम् कालपाशविनिर्मोक्त्रं कर्मबन्धविमोचनं मोहान्धकारनाशाय भजे कालान्तकप्रभुम् भीतानां भयभङ्गाय शरणागतपालकम् अनाथानां गतिन्नाथं नमामि भैरवं प्रभुम् दुष्टदर्पविनाशाय धर्मसंस्थापनाय च साधूनां हितकर्तारं वन्दे रुद्रांशसम्भवम् श्मशानभूमिसंवासं वैराग्यपरमाश्रयम् जीवनस्य क्षणत्वं यः बोधयत्यन्तरात्मनि अविद्यागहनध्वान्तभास्करं ज्ञानरूपिणम् हृदयस्थं महादीप्तं ध्यायामि भैरवं सदा लोभमोहभयक्रोध शोकदुःखविनाशकम् शरणं सर्वभूतानां भैरवं तं नमाम्यहम् रिक्तहस्तोऽपि यो भक्त्या समुपेत्य नमेद्विभुम् तस्य भक्तिं समालम्ब्य कृपां कुर्यात् कृपानिधिः प्रभाते यः पठेन्नित्यं भक्त्या भैरवसंस्तवम् मनसः शुद्धिमाप्नोति धैर्यं च लभते नरः सायं यः कीर्तयेद्भक्त्या भैरवं परमेश्वरम् तस्य चित्ते स्थिरा शान्तिः तस्य मार्गे शुभं भवेत् आपद्भिः पीडितो भक्तः स्मृत्वा भैरवमीश्वरम् धैर्यमाप्नोति शीघ्रं सः कृपां लभति शङ्करात् न राज्यं न धनं याचे न याचे स्वर्गसम्पदम् भवभक्तिं त्वयि स्थिरां मे देहि नाथ महाभैरव अन्तकालेऽपि नेनाथ त्वन्नामैव मुखे भवेत् त्वत्पादाम्बुजयोर्भक्तिः जन्म जन्मनि मेस्तु च त्वमेव माता मे नाथ त्वमेव परमं धनं त्वमेव बन्धुश्च सुहृत् त्वमेव शरणं मम काशावाय दिवादेशे यत्र कुत्रापि मानवः भक्त्या स्मरति यो भैरवं तत्रैव काशी
काशिका शुभा रुद्रस्य हृदयं ज्ञात्वा भैरवस्य स्वरूपकम् यः पठेत् श्रद्धया नित्यं शिवभक्तिं स विन्दति नमस्ते भैरवेशाय नमस्ते कालरूपिणे नमस्ते रुद्ररूपाय नमस्ते भक्तवत्सल नमस्ते दीननाथाय नमस्ते करुणाकर नमस्ते विश्वनाथाय नमस्ते कालभैरव भक्तिं मे देहि नाथ त्वं शुद्धिं देहि मनस्थितो ज्ञानं देहि दयां देहि मोक्षमार्गं प्रदर्शय जयतु भैरवो देवः जयतु भक्तवत्सलः जयतु काशिकानाथ जयतु त्रिपुरान्तकः कालभैरवमाश्रित्य निर्भयो भव मानव शिवनावसुधों पीत्वा शिवमन्ते वगच्छति ॐ भैरवाय नमः ॐ महाभैरवाय नमः दिगम्बरं महाघोरं दयापूर्णं कृपानिधिं दुर्गेयं देवदेवेशं ध्यायामि भैरवं प्रभुम्